शान्त्यध्यायः। हरि ॐ मरीचं वाचं प्रपद्ये मनोजजुः प्रपद्ये शामप्राणं प्रपद्ये चक्षुः श्रोत्रं प्रपद्ये वागोजः सहौजो मयि प्राणापानौ जन्मे छिदिरं चक्षुको हृदयस्य मनसो वाति तृणं बृहस्पतिर्मे तद्दधातु सन्नो भवतु भुवनस्य जस्पतिः भूर्भुवः स्वः। कया नक्षत्र आभुवदूति सदा वृदः सखा कया सचिष्टया वृता कस्त्वा सत्यो मदानां मग्गुं हिष्टो मत्सदन्धसः दृढाचिदारुजे वसु अभिखुणः सखीनामविता जरित्रीणां शतं भवास्युतिभिः कया त्वन्न ऊतिया विप्रमन्दसे बृहन्न कया स्तोत्रिभ्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे सञ्चतुष्पदे शन्नो मित्रः शं वरुणः सन्नो भवत्वर्जमा शन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः सन्नो वातः पवतां सन्नस्तपतु सूर्यः सन्नः कनिक्रददेवः प्रजन्यो अविबरेखतु अहानिशं भवन्तु नः सगुं रात्रिः प्रतिदीयतां सन्न इन्द्राग्नि भवतामौभिः सन्न इन्द्रा वरुणारातहव्या सन्न इन्द्रा पूखणा वाजसातौ शमिन्द्रा सोमा सुविताय संज्यो शन्नो देवीरविष्ठय आपो भवन्तु पीतये संज्योरविस्रवन्तु नः श्योना पृथिवीनो भवानिक्षरा निवेशनि यच्छानः शर्मशप्रथाः आपो इष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवोर्जस्य क्षयाय जिन्वथ आपो जनयथा च न द्युः शान्तिरन्तरिक्षगो शान्तिः पृथिवी शान्तिरापः शान्तिरोखदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्ति ब्रह्म शान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः श्यामा शान्तिरेधि धृते द्रिगुंहमा मित्रस्य मा चक्षुषा सर्वाणि भूतानि समीक्षन्तां मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते द्विगुंहमाज्योक्ते सन्दृशि जीव्या संयोक्ते सन्दृशि जीव्या सम्म नमस्ते हरसे शोचिके नमस्ते अस्त्वर्चिके अन्यास्ते अस्मत्पन्तु हेतयः पावको अस्मभ्यगुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते स्तन इत्नवे नमस्ते भगवन्नस्तु जतः स्वः शमीहसे
यतो यतः समीयसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः सुमित्रिया न आप ओषधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोष्मान् द्वेष्टिजं च वयं द्विग्मः तच्चक्षुर्देवहितं पुरस्ताच्छुक्रमुच्चरद पश्येम शरदः शतं जीवेम शरदः शतगुं शृणुयाम शरदः शतं पब्रवाम शरदः शतं मदीनाश्याम शरदः शतं भूयश्च शरदः शतात हरिः ॐ।